अध्यायः मध्यमचरित्रम् ध्यानम् ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकाम् रक्तालिप्तपयोधराम् जपवटीम् विद्यामभीतिम् वरम् हस्ताब्जैर्दधतीम् त्रिनेत्रविलसद्भक्तारविन्दश्रियम् देवीम् बद्धहिमांशुरत्नमुकुटाम् वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानम् तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरगोपाद्ययौ योद्धुमथाम्बिकाम् स देवीम् शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारम् चैव वाजिनाम् चिच्छेद च धनुःसद्यो ध्वजम् जाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुकैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावद ताम् देवीम् खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजम् प्राप्य पकार नृपनन्दन ततो जग्राह शूलम् स कोपादरुणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्याम् महासुरः जाज्वल्यमानम् तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा ददाप तच्छूलम् देवी शूलममुञ्चत तच्छूलम् शतधातेन नीतम् स च महासुरः हते तस्मिन् महावीर्ये महिषस्य समुपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिम् मुमोचाथ देव्यास्तामम्बिकादृतम् पुङ्गाराभिहताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलम् बाणैस्तदपि साक्षिणत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीम् गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिला वृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालाश निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् बाष्कलम् भिन्दिपालेण बाणैस्ताम्रन्तथान्धकम् उग्रास्यमुग्रवीर्यम् च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडारस्यासि नाकायात् पातयामास वैशिरः दुर्धरम् दुर्मुखम् चोभौ शिरैर्निर्णेयमक्षयम् एवम् संक्षीयमाने दुःस्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास ताङ्गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्याम् च विदारितान् वेगेन कांश्चिदवरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानेकमभ्यधावत सोऽसुरः सिंहम् हन्तुम् महादेव्या कोपम् चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यक्षुरक्षुण्णमहीतलः शृङ्गाभ्याम् पर्वतानुश्चाश्चिक्षेप च ननाद च
वेगभ्रमन विक्षुन्ना मही तस्य व्यशीर्यता लांगूलेना हतश्चाभ्य प्लावयामास सर्वतः धृतशृंग विभिन्नाश्च खंडं खंडं ययुर्घणाः श्वासा निलास्ताश्चतशो निपेतुर्नभसोचलाः इति क्रोध समाध्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं दम्भबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं दञ्चकर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्दता ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरस्योऽपि बलवीर्यमजोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाचलं मदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणं मूढमधु यावत् पिबाम्यहम् मया त्वयि हरेत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात्ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्त्वा निपातितः ततोहाहा कृतं सर्वं दैत्यसैन्यन्ननाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः दुष्टुभुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नरतश्चाप्सरोगणाः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः।